अथ निर्वाणषट्कम्। मनोबोधहंकारचित्तानि नाहं न च श्रोत्रजिह्वे न च घ्राणनेत्री न च व्योमभूमिर्न तेजो न वायुश्चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहम्। न च प्राणसंगो न विपञ्चवायुर्न वा सप्तधातुर्न वा पञ्चकोश न वाक्पाणिपादो न चोपस्थपायुश्चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहम्। न मे द्वेषरागो न मे लोभमोहो मदो नैव मेनेव मात्सर्यभावः न धर्मो न चार्थो न कामो न मोक्षश्चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहम्। न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थं न वेदा न यज्ञः अहं भोजनं नैव भोज्यं न भोक्ता चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहम्। न मृत्युर्न शङ्का न मे जातिभेद पिता नैव मेनेव माता न जन्म न बन्धुर्न मित्रं गुरुनेव शिष्यश्चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहम्। अहं निर्विकल्पो निराकाररूपो विभुर्व्याप्य सर्वत्र सर्वेन्द्रियाणां सदा मे समत्वं न मुक्तिर्न बन्धश्चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहं चिदानन्दरूपः शिवोऽहं शिवोऽहम्। इति श्रीमत्शङ्कराचार्यविरचितं निर्वाणषट्कं सम्पूर्णम्।